मित्राणि नमस्कारः। मणिका इति नवमकक्षायाः अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं चतुर्थस्य अभ्यासस्य सप्तमं भागं पठामः। अधुना अस्मिन् प्रकरणे विसर्गस्य स्थाने ऋ इति वर्णः कथं भवति इति विषयं पठामः। ध्यानेन श्रुणुता, यदि विसर्गस्य स्थाने ऋ इति आदेशः करणीयः तर्हि विसर्गात् पूर्वम् अ इति अथवा आ इति स्वरः न भवेत्, अन्ये स्वराः भवितुमर्हन्ति। इत्युक्ते अकारभिन्नाः अथवा आकारभिन्नाः स्वराः विसर्गात् पूर्वं भवेयुः। अधुना विसर्गात् परे किं किं भवेत् इत्यपि विचारयामः। विसर्गात् परे यः कोऽपि स्वरः भवितुमर्हति अथवा कस्यापि वर्गस्य तृतीयः वर्णः भवेत् अथवा कस्यापि वर्गस्य चतुर्थः वर्णः भवेत् अथवा कस्यापि वर्गस्य पञ्चमः वर्णः भवेत् अथवा य ऋ ल व इति एतेषु यः कोऽपि अन्तस्थः वर्णः भवेत् अथवा ह इति वर्णः भवेत्। अधुना अधोलिखितेषु पदेषु विसर्गात् पूर्वं यत्र अकारः नास्ति अथवा आकारः नास्ति तत्र शुद्धम् इति चिह्नं स्थापयत। गोपः, अत्र विसर्गात् पूर्वम् अकारः अस्ति अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। लताः, अत्र विसर्गात् पूर्वम् आकारः अस्ति अतः अत्रापि कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। महिषीः, अत्र विसर्गात् पूर्वम् ई इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। मुनिः, अत्र विसर्गात् पूर्वम् इ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। एतैः, अत्र विसर्गात् पूर्वम् ऐ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। सूर्यः, अत्र तु विसर्गात् पूर्वम् अ इति स्वरः अस्ति अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। रामैः, अत्र विसर्गात् पूर्वम् ऐ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। पत्युः, अत्र विसर्गात् पूर्वम् उ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। ताः, अत्र तु विसर्गात् पूर्वम् आ इति स्वरः अस्ति अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। धेनुः, अत्र विसर्गात् पूर्वम् उ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। धेन्वाः, अत्र विसर्गात् पूर्वम् आ इति स्वरः अस्ति अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। लतायाः, अत्र विसर्गात् पूर्वम् आ इति स्वरः अस्ति अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। कर्मणः, अत्र विसर्गात् पूर्वम् अ इति स्वरः अस्ति अतः कोष्ठके अशुद्धम् इति चिह्नं स्थापयामः। धेनुभिः, अत्र विसर्गात् पूर्वम् इ इति अकारभिन्नः आकारभिन्नः च
स्वरः अस्ति अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः अधुना उपरि उक्तान् नियमान् स्मृत्वा अधोलिखितेषु पदेषु सन्धिं कुरुत महिषीः इति इत्यत्र विसर्गात् पूर्वं न तु अकारः अस्ति न च आकारः अस्ति अत्र तु विसर्गात् पूर्वं ईकारः अस्ति विसर्गात् परे इ इति स्वरः अपि अस्ति अतः विसर्गस्य स्थाने ऋ इति आदेशः भवति महिषीर् इति स्थितिः भवति ऋ इ इति अनयोः संयोगेन महिषीरिति इति सन्धिः भवति मुनिः गच्छति इत्यत्र विसर्गात् पूर्वम् इकारः अस्ति विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इति अस्ति अतः विसर्गस्य स्थाने ऋ इति वर्णः भवति मुनिर्गच्छति इति स्थितिः भवति संयोगेन ऋवर्णः गवर्णस्य उपरि गत्वा तिष्ठति मुनिर्गच्छति इति सन्धिः भवति तैः भक्ष्यते इत्यत्र विसर्गात् पूर्वम् अकारः अस्ति वा अकारः नास्ति खलु आकारः अस्ति वा नैव आकारः अपि विसर्गात् पूर्वं नास्ति विसर्गात् पूर्वम् अकारभिन्नः आकारभिन्नः च ऐ इति स्वरः अस्ति विसर्गात् परे कः वर्णः अस्ति विसर्गात् परे पवर्गस्य चतुर्थः वर्णः भ इति अस्ति तर्हि विसर्गस्य स्थाने ऋ इति आदेशः भवति वा सत्यं भवति कथं ऋ इति आदेशः भवति यदि विसर्गात् परे कस्यापि वर्गस्य चतुर्थः वर्णः भवति तर्हि विसर्गस्य स्थाने ऋ इति आदेशः भवति इति नियमः अस्ति खलु उत्तमं तर्हि का स्थितिः भवति तैर् भक्ष्यते इति स्थितिः भवति संयोगेन तैर्भक्ष्यते इति सन्धिः भवति धेनुः धावति इत्यत्र विसर्गात् पूर्वम् उकारः अस्ति विसर्गात् परे तवर्गस्य चतुर्थः वर्णः ध इति अस्ति अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति धेनुर्धावति इति भवति संयोगेन धेनुर्धावति इति सन्धिः भवति एतैः नम्यते इत्यत्र विसर्गात् पूर्वम् अकारः नास्ति आकारः अपि नास्ति विसर्गात् पूर्वम् ऐ इति स्वरः अस्ति विसर्गात् परे तवर्गस्य पञ्चमः वर्णः न इति अस्ति अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति एतैर् नम्यते इति भवति संयोगेन ऋवर्णः नकारस्य उपरि तिष्ठति एतैर्नम्यते इति सन्धिः भवति जनैः गम्यते इत्यत्र विसर्गात् पूर्वम् ऐ इति स्वरः अस्ति विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इति अस्ति अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति जनैर्गम्यते इति भवति मेलनेन जनैर्गम्यते इति सन्धिः भवति पत्युः गृहम् इत्यत्र विसर्गात् पूर्वम् उ इति स्वरः अस्ति विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इति अस्ति अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति पत्युर्गृहम् इति भवति मेलनेन पत्युर्गृहम् इति सन्धिः भवति धेनुभिः आगतम् इत्यत्र विसर्गात् पूर्वम् इ इति स्वरः अस्ति विसर्गात् परे आ इति स्वरः अस्ति अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति धेनुभिरागतम् इति भवति मेलनेन धेनुभिरागतम् इति सन्धिः भवति
उत्तमम्। अधुना अधोलिखितयोः पदयोः सन्धिं कुरुत। पुनः अत्र ध्यानेन श्रुणुता अव्ययानां कृते केचन नियमाः स्मर्तव्याः। पुनः इति अव्ययं भवति। यद्यपि अत्र विसर्गात् पूर्वम् अकारः अस्ति, तथापि अत्र विसर्गस्य स्थाने रुवर्णः एव भवति। एषः नियमः अव्ययस्य कृते एव भवति। अव्ययस्य विसर्गात् परे अधोलिखितेषु कश्चन वर्णः भवेत्। विसर्गात् परे यः कोऽपि स्वरः भवितुमर्हति, अथवा कस्यापि वर्गस्य तृतीयः वर्णः भवेत्, अथवा कस्यापि वर्गस्य चतुर्थः वर्णः भवेत्, अथवा कस्यापि वर्गस्य पञ्चमः वर्णः भवेत्, अथवा य ऋ ल व इति एतेषु यः कोऽपि अन्तस्थः वर्णः भवेत्, अथवा ह इति वर्णः भवेत्। अतः पुनः अत्र इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति, यतः पुनः इति अव्ययम् अस्ति। विसर्गात् परे स्वरः अपि अस्ति। पुनर् अत्र इति भवति। मेलनेन पुनरत्र इति सन्धिः भवति। पुनोत्र तु अशुद्धं भवति। एवमेव प्रातः गच्छति इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति, यतः प्रातः इति अव्ययम् अस्ति। विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इत्यपि अस्ति। प्रातर् गच्छति इति भवति। मेलनेन प्रातर्गच्छति इति सन्धिः भवति। प्रातो गच्छति इति तु अशुद्धं भवति। प्रातः उदेति इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति, यतः प्रातः इति अव्ययम् अस्ति। विसर्गात् परे स्वरः अस्ति। प्रातर् उदेति इति भवति। मेलनेन प्रातरुदेति इति सन्धिः भवति। पुनः उपविशति इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति, यतः पुनः इति अव्ययम् अस्ति। विसर्गात् परे स्वरः अपि अस्ति। पुनर् उपविशति इति भवति। मेलनेन पुनरुपविशति इति सन्धिः भवति। पुनः आस्ते इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति, यतः पुनः इति अव्ययम् अस्ति। विसर्गात् परे स्वरः अपि अस्ति। पुनर् आस्ते इति भवति। संयोगेन पुनरास्ते इति सन्धिः भवति। प्रातः उत्तिष्ठति इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति, यतः प्रातः इति अव्ययम् अस्ति। विसर्गात् परे स्वरः अस्ति। प्रातर् उत्तिष्ठति इति भवति। संयोगेन प्रातरुत्तिष्ठति इति सन्धिः भवति। प्रातः वन्दनीयः इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति, यतः प्रातः इति अव्ययम् अस्ति। विसर्गात् परे अन्तस्थवर्णः व इति अस्ति। प्रातर् वन्दनीयः इति भवति। संयोगेन प्रातर्वन्दनीयः इति सन्धिः भवति। मित्राणि, एवं प्रकारेण विसर्गस्य स्थाने कुत्र कुत्र ऋवर्णः आगच्छति इति अस्माभिः ज्ञातव्यं भवति। चतुर्थस्य पाठस्य सप्तमः भागः अत्र समाप्तः भवति। मिलामः अग्रिमे भागे। धन्यवादः।